लक्ष्मीहृदयस्तोत्रम्। श्रीमहालक्ष्म्यै नमः। अस्य श्रीलक्ष्मीहृदयस्तोत्रमहामन्त्रस्य भार्गवऋषिः अनुष्टुपादीनि नानाछन्दांसि आद्यादि श्रीमहालक्ष्मीर्देवता। श्रीं बीजं ह्रीं शक्तिः ऐं कीलकम्। श्रीमहालक्ष्मी प्रसादसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। हस्तद्वयेन कमले धारयन्तीं स्वलीलया हारनूपुरसंयुक्तां लक्ष्मीं देवीं विचिन्तये। पीतवस्त्रां सुवर्णाङ्गीं पद्महस्ताङ्कजान्वितां लक्ष्मीं ध्यात्वेति मन्त्रेण स भवेत् पृथिवीपतिः। मातुलिङ्गं गदां खेटं पानपात्रं च बिभ्रतीं नागं लिङ्गं च योनिं च बिभ्रतीं चैव मूर्धनि। वन्दे लक्ष्मीं परशिवमयीं शुद्धजाम्बूनदाभां तेजोरूपां कनकवसनां सर्वभूषोज्ज्वलाङ्गीं। बीजापूरं कनककलशं हेमपद्मे दधानाम् आद्यां शक्तिं सकलजननीं विष्णुवामाङ्कसंस्थाम्। अथ लक्ष्मीहृदयस्तोत्रम्। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं सर्वकामफलावाप्तिसाधनैकसुखावहाम्। स्मरामि नित्यं देवेशि त्वया प्रेरितमानसः त्वदाज्ञां शिरसा धृत्वा भजामि परमेश्वरीम्। समस्तसम्पत्सुखदां महाश्रियम् समस्तसौभाग्यकरीं महाश्रियम् समस्तकल्याणकरीं महाश्रियम् भजाम्यहं ज्ञानकरीं महाश्रियम्। विज्ञानसम्पत्सुखदां सनातनीं विचित्रवाग्भूतिकरीं मनोहराम् अनन्तसौभाग्यसुखप्रदायिनीं नमाम्यहं भूतिकरीं हरिप्रियाम्। समस्तभूतान्तरसंस्थिता त्वम् समस्तभूतेश्वरि विश्वरूपे तन्नास्ति यत्त्वद्व्यतिरिक्तवस्तु त्वत्पादपद्मं प्रणमाम्यहं श्रीः। दारिद्र्यदुःखौगतमोपहन्त्री त्वत्पादपद्मं मयि सन्निधत्स्व। दीनार्तिविच्छेदनहेतुभूतैः कृपाकटाक्षैरभिषिञ्च मां श्रीः। अम्ब प्रसीद करुणासुधयार्द्रदृष्ट्या मां त्वत्कृपाद्रविणगेहमिमं कुरुष्व। आलोकय प्रणतहृद्गतशोकहन्त्री त्वत्पादपद्मयुगलं प्रणमाम्यहं श्रीः। शान्त्यै नमोऽस्तु शरणागतरक्षणायै कान्त्यै नमोऽस्तु कमनीयगुणाश्रयायै। शान्त्यै नमोऽस्तु दुरितक्षयकारणायै दात्यै नमोऽस्तु धनधान्यसमृद्धिदायै। शक्त्यै नमोऽस्तु शशिशेखरसंस्तुतायै रत्यै नमोऽस्तु रजनीकरसोदरायै। भक्त्यै नमोऽस्तु भवसागरतारकायै मत्यै नमोऽस्तु मधुसूदनवल्लभायै। लक्ष्म्यै नमोऽस्तु शुभलक्षणलक्षितायै सिद्ध्यै नमोऽस्तु सुरसिद्धसुपूजितायै। धृत्यै नमोऽस्त्वमितदुर्गतिभञ्जनायै दत्यै नमोऽस्तु वरसद्गतिदायिकायै। देव्यै नमोऽस्तु दिवि देवगणार्चितायै भूत्यै नमोऽस्तु भुवनार्तिविनाशनायै। दान्त्यै नमोऽस्तु धरणीधरवल्लभायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। सुतीव्रदारिद्र्यविदुःखहन्त्र्यै नमोऽस्तु ते सर्वभयापहन्त्र्यै। श्रीविष्णुवक्षस्थलसंस्थितायै नमो नमः सर्वविभूतिदायै। जयतु जयतु लक्ष्मीर्लक्षणालङ्कृताङ्गी जयतु जयतु पद्मा पद्मसद्माभिवन्द्या।
जयतु जयतु विद्या विष्णुवामाङ्कसंस्था जयतु जयतु सम्यक् सर्वसम्पत्करी श्रीः जयतु जयतु देवी देवसङ्घाभिपूज्या जयतु जयतु भद्रा भार्गवी भाग्यरूपा जयतु जयतु नित्या निर्मलज्ञानवेद्या जयतु जयतु सत्या सर्वभूतान्तरस्था जयतु जयतु रम्या रत्नगर्भान्तरस्था जयतु जयतु शुद्धा शुद्धजाम्बूनदाभा जयतु जयतु कान्ता कान्तिमद्भासिताङ्गी जयतु जयतु शान्ता शीघ्रमागच्छ सौम्ये यस्याः कलायाः कमलोद्भवाद्याः रुद्राश्च शक्रप्रमुखाश्च देवाः जीवन्ति सर्वेऽपि सशक्तयस्ते प्रभुत्वमाप्ताः परमायुषस्ते लिलेखनिटिले विधिर्ममलिपिं विसृज्यान्तरम् त्वया विलिखितव्यमेतदिति तत्फलप्राप्तये तदन्तरतले स्फुटं कमलवासिनि श्रीलिमाम् समर्पय समुद्रिकां सकलभाग्यसंसूचिकाम् तलितं तिमिरं भाले स्फुटं कमलवासिनि श्रियं समुद्रजे देहि सर्वसौभाग्यसूचिकाम् कलया ते यथा देवि जीवन्ति सचराचराः तथा सम्पत्करी लक्ष्मीः सर्वदा सम्प्रसीद मे यथा विष्णुर्ध्रुवे नित्यं स्वकलां सन्न्यवेशयत् तथैव स्वकलां लक्ष्मीं मयि सम्यक् समर्पय सर्वसौख्यप्रदे देवि भक्तानामभयप्रदे अचलां कुरु यत्नेन कलां मयि निवेशिताम् मुदास्तां मत्फाले परमपदलक्ष्मी स्फुटकला सदा वैकुण्ठश्रीर्निवसतु कला मे नयनयोः वसेत् सत्ये लोके मम वचसि लक्ष्मीर्वरकला श्रियश्वेतद्वीपे निवसतु कला मे स्वकरयोः तावन्नित्यं ममाङ्गेषु क्षीराब्धौ श्रीकला वसेत् सूर्याचन्द्रमसौ यावद्यावल्लक्ष्मीपतिश्रिया सर्वमङ्गलसम्पूर्णा सर्वैश्वर्यसमन्विता आद्यादिश्रीर्महालक्ष्मीस्त्वत्कला मयि तिष्ठतु अज्ञानतिमिरं हन्तुं शुद्धज्ञानप्रकाशिका सर्वैश्वर्यप्रदा मेस्तु त्वत्कला मयि संस्थिता अलक्ष्मीं हरतु क्षिप्रं तमः सूर्यप्रभा यथा वितनोतु मम श्रेयस्त्वत्कला मयि संस्थिता ऐश्वर्यमङ्गलोत्पत्तिस्त्वत्कलायां निधीयते मयि तस्मात् कृतार्थोऽस्मि पात्रमस्मि स्थितेस्तव भवतावेश भाग्यार्हो भाग्यवानस्मि भार्गवी त्वत्प्रसादात् पवित्रोऽहं लोकमातर्नमोऽस्तु ते पुनासि मां त्वत्कलयैव यस्मात् अतः समागच्छ ममाकृतस्त्वम् परं पदं श्रीर्भव सुप्रसन्ना मय्यच्युतेन प्रविशादिलक्ष्मीः श्रीवैकुण्ठस्थिते लक्ष्मीः समागच्छ ममाकृतः नारायणेन सह मां कृपादृष्ट्यावलोकय सत्यलोकस्थिते लक्ष्मीस्त्वं ममागच्छ सन्निधिम् वासुदेवेन सहिता प्रसीद वरदा भव श्वेतद्वीपस्थिते लक्ष्मी शीघ्रमागच्छ सुव्रते विष्णुना सहिते देवी जगन्मातः प्रसीद मे क्षीरामुधिस्थिते लक्ष्मी समागच्छ समाधवे त्वत्कृपादृष्टिसुधया सततं मां विलोकय रत्नगर्भस्थिते लक्ष्मीः परिपूर्णे हिरण्मयि समागच्छ समागच्छ स्थित्वाशु पुरतो मम स्थिरा भव महालक्ष्मीर्निश्चला भव निर्मले प्रसन्ने कमले देवि प्रसन्न हृदया भव श्रीहरे श्रीमहाभूते त्वदन्तस्थं महानिधिम् शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय वसुन्धरे श्रीवसुधे वसुदोग्ध्रिकृपामयि त्वत्कुक्षिगत सर्वस्वं शीघ्रं मे सम्प्रदर्शय
विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे त्वद्गर्भगत हेमादीन् सम्प्रदर्शय दर्शय रसातलगते लक्ष्मी शीघ्रमागच्छ मे पुरः न जाने परमं रूपं मातर्मे सम्प्रदर्शय आविर्भव मनोवेगात् शीघ्रमागच्छ मे पुरः मा वत्स भैषीरित्युक्त्वा कामं गौरिव रक्ष माम् देवि शीघ्रं समागच्छ धरणी गर्भसंस्थिते मातस्त्वद्भृत्य भृत्योऽहं मृगये त्वां कुतूहलात् उत्तिष्ठ जागृहि त्वं मां समुत्तिष्ठ सुजागृहि अक्षयान् हेमकलशान् सुवर्णेन सुपूरितान् निक्षेपान् मे समाकृष्य समुद्धृत्य ममाकृतः समुन्नतानना भूत्वा समाधेहि धरान्तरात् मत्सन्निधिं समागच्छ मदाहित कृपारसात् प्रसीद श्रेयसां दोग्ध्री लक्ष्मीर्मे नयनाकृतः अत्रोपविश्य लक्ष्मीस्त्वं स्थिरा भव हिरण्मयी सुस्थिरा भव सम्प्रीत्या प्रसीद वरदा भव आनीय त्वं तथा देवि निधिं मे सम्प्रदर्शय अद्यक्षणेन सहसा दत्त्वा संरक्ष मां सदा मयि तिष्ठ तथा नित्यं यथेन्द्रादिषु तिष्ठसि अभयं कुरु मे देवि महालक्ष्मीर्नमोऽस्तु ते समागच्छ महालक्ष्मी शुद्धजाम्बूनदप्रभे प्रसीद पुरतः स्थित्वा रणतं मां विलोकय लक्ष्मीर्भुवं गता भासि यत्र यत्र हिरण्मयी तत्र तत्र स्थिता त्वं मे तव रूपं प्रदर्शय क्रीडन्ती बहुधा भूमौ परिपूर्णकृपामयी मम मूर्धनि ते हस्तमविलम्बितमर्पय फलद्भाग्योदये लक्ष्मीः समस्तपुरवासिनी प्रसीद मे महालक्ष्मीः परिपूर्णमनोरथे अयोध्यादिषु सर्वेषु नगरेषु समास्थिते वैभवैर्विविधैर्युक्तैः समागच्छ मुदान्विते समागच्छ समागच्छ ममाग्रे भव सुस्थिर करुणारसनिष्यन्द नेत्रद्वय विलासिनी सन्निधत्स्व महालक्ष्मीस्त्वत्पाणिं मम मस्तके करुणासुधया मां त्वमभिषिञ्च स्थिरीकुरु सर्वराजगृहे लक्ष्मीः समागच्छ मुदान्विते स्थित्वा शुपुरतो मेद्यप्रसादेनाभयं कुरु सादरं मस्तके हस्तं मम त्वं कृपयार्पय सर्वराजगृहे लक्ष्मीस्त्वत्कलामयि तिष्ठतु आद्यादिश्रीमहालक्ष्मीर्विष्णुवामाङ्कसंस्थिते प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतम् प्रसीद मे महालक्ष्मी सुप्रसीद महाशिवे अचला भव सम्प्रीत्या सुस्थिरा भव मद्गृहे यावत् तिष्ठन्ति वेदाश्च यावत् चन्द्रदिवाकरौ यावत् विष्णुश्च यावत् त्वं तावत् कुरु कृपां मयि चान्द्रीकला यथा शुक्ले वर्धते सा दिने दिने तथा दया ते मय्येव वर्धतामभिवर्धताम् यथा वैकुण्ठनगरे यथा वै क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह योगिनां हृदये नित्यं यथा तिष्ठसि विष्णुना तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह नारायणस्य हृदये भवति यथास्ते नारायणोऽपि तव हृत्कमले यथास्ते नारायणस्त्वमपि नित्यमुभौ तथैव तौ तिष्ठतां हृदि ममापि दयान्वितौ श्रीः विज्ञानवृद्धिं हृदये कुरु श्रीः सौभाग्यवृद्धिं कुरु मे गृहे श्रीः दयासुवृष्टिं कुरुतां मयि श्रीः सुवर्णवृष्टिं कुरु मे गृहे श्रीः न मां त्यजेथाश्रितकल्पवल्ली सद्भक्तचिन्तामणिकामधेनो विश्वस्य मातर्भव सुप्रसन्ना
गृहे कलत्रेषु च पुत्रवर्गे आद्यादिमाये त्वमजाण्डबीजम् त्वमेव साकार निराकृतिस्त्वम् त्वया धृताश्चाब्ज भवाण्डसङ्घाः चित्रम् चरित्रम् तव देवि विष्णोः ब्रह्मरुद्रादयो देवा वेदाश्चापि न शक्नुयुः महिमानं तव स्तोतुम् मन्दोऽहम् शक्नुयाम् कथम् अम्ब त्वत्वत्सवाक्यानि सूक्तानि यानि च तानि स्वीकुरु सर्वज्ञे दयालुत्वेन सादरम् भवतीं शरणं गत्वा कृतार्थाः स्युः पुरातनाः इति सञ्चिन्त्य मनसा त्वामहं शरणं व्रजे अनन्ता नित्यसुखिनः त्वत्परायणाः इति वेदप्रमाणाद्धि देवि त्वां शरणं व्रजे तव प्रतिज्ञामद्भक्ता न नश्यन्तीत्यपि क्वचित् इति सञ्चिन्त्य प्राणान् सन्धारयाम्यहम् त्वदधीनस्त्वहं मातस्त्वत्कृपा मयि विद्यते यावत् सम्पूर्णकामस्यान् तावद्देहि दयानिधे क्षणमात्रं न शक्नोमि जीवितुं त्वत्कृपां विना न जीवन्तीह जलजा जलं त्यक्त्वा जलग्रहाः यथा हि पुत्रवात्सल्यात् जननी प्रस्नुतस्तनी वत्संवरितमागत्य सम्प्रीणयति वत्सला यदि स्याम् तव पुत्रोऽहं माता त्वं यदि मामकी दयापयोधरस्तन्यसुधाभिरभिषिञ्च माम् मृत्यो न गुणलेशोऽपि मयि दोषैकमन्दिरे पांसूनां वृष्टिबिन्दूनां दोषाणां च न मे मतिः पापिनामहमेवाग्र्यो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये विधिनाहं न सृष्टश्चेन्न स्यात् तव दयालुता आमयो वा न सृष्टश्चेदौषधस्य वृथोदयः कृपामदग्रजा किं ते त्वहं किं वा तदग्रजः विचार्य देहि मे वित्तं तव देवि दयानिधे माता पिता त्वं गुरु सद्गतिश्रीः त्वमेव सञ्जीवन हेतुभूता अन्यन्न मन्ये जगदेकनाथे त्वमेव सर्वं मम देवि सत्ये आद्यादिलक्ष्मीर्भव सुप्रसन्ना विशुद्ध विज्ञान सुखैकदोग्ध्री अज्ञानहन्त्री त्रिगुणातिरिक्ता प्रज्ञाननेत्री भव सुप्रसन्ना अशेषवाग्जाड्यमलापहारिणी नवन्नवं स्पष्टसुवाक्प्रदायिनी ममेह जिह्वाग्रसुरङ्गनर्तिनी भव प्रसन्ना वदने च मे श्रीः समस्तसम्पत्सु विराजमाना समस्ततेजश्चय भासमाना विष्णुप्रिये त्वं भव दीप्यमाना वाग्देवता मे वदने प्रसन्ना सर्वप्रदर्शे सकलार्थदे त्वं प्रभासु लावण्यदया प्रदोग्ध्री सुवर्णदे त्वं सुमुखी भव श्रीः हिरण्मयी मे नयने प्रसन्ना सर्वार्थदा सर्वजगत्प्रसूतिः सर्वेश्वरी सर्वभयापहन्त्री सर्वोन्नता त्वं सुमुखी भव श्रीः हिरण्मयी मे नयने प्रसन्ना समस्तविघ्नौघविनाशकारिणी समस्तभक्तोद्धरणे विचक्षणा अनन्तसौभाग्यसुखप्रदायिनी हिरण्मयी मे नयने प्रसन्ना देवि प्रसीद दयनीयतमाय मह्यम् देवाधिनाथ भव देवगणाभिवन्द्ये मातस्तथैव भव सन्निहितादृशोर्मे पत्या समं मम मुखे भव सुप्रसन्ना मा वत्स भैरभयदानकरोऽर्पितस्ते मौलौ ममेति मयि दीनदयानुकम्पे मातः समर्पय मुदा करुणाकटाक्षम् माङ्गल्यबीजविहनसृज जन्म मातः कटाक्ष इह कामधुक्तव मनस्तु चिन्तामणिः करः सुरतरुः सदा नमणिधिस्त्वमेवेन्दिरे
भवेत्तव दयारसो मम रसायनं चान्वहम् मुखं तव कलानिधिर्विविधवाञ्छितार्थप्रदम् यथा रसस्पर्शनतो यशोऽपि सुवर्णता स्यात् कमले तथा ते कटाक्षसंस्पर्शनतो जनानाम् अमङ्गलानामपि मङ्गलत्वम् देहीति नास्तीति वचः प्रवेशात् भीतो रमे त्वां शरणं प्रपन्नः अतः सदास्मिन्नभयप्रदा त्वं सहैव पत्या मयि सन्निधेहि कल्पद्रुमेण मणिना सहिता सुरम्या श्रीस्ते कलामयि रसेन रसायनेन आस्तां यतो मम शिरः करदृष्टिपादस्पृष्टा सुवर्णवपुषस्थिरजङ्गमा स्युः आद्यादिविष्णो स्थिरधर्मपत्नी त्वमेव पत्या मयि सन्निधेहि आद्यादिलक्ष्मीस्त्वदनुग्रहेण पदे पदे मे निधिदर्शनं स्यात् आद्यादिलक्ष्मी हृदयं पठेद्यः स राज्यलक्ष्मीमचलां तनोति महादरिद्रोऽपि भवेद्धनाढ्यः तदन्वये श्रीस्थिरतां प्रयाति यस्य स्मरणमात्रेण तुष्टा स्यात् विष्णुवल्लभ तस्याभीष्टं ददत्याशुतं पालयति पुत्रवत् इदं रहस्यं हृदयं सर्वकामफलप्रदम् जपः 500 तु पुरश्चरणमुच्यते त्रिकालमेककालं वा नरो भक्तिसमन्वितः यः पठेत् शृणुयाद्वापि स याति परमां श्रियम् महालक्ष्मीं समुद्दिश्य निशि भार्गववासरे इदं श्रीहृदयं जप्त्वा 5 वारं धनी भवेत् अनेन हृदयेनान्नं गर्भिण्या अभिमन्त्रितम् ददाति तत्कुले पुत्रो जायते श्रीपतिः स्वयम् नरेण वाथवा नार्या लक्ष्मी हृदयमन्त्रिते जले पीते च तद्वंशे मन्दभाग्यो न जायते य आश्विने मासि च शुक्लपक्षे रमोत्सवे सन्निहितैकभक्त्या पठेत् तथैकोत्तरवारवृद्ध्या लभेत् स सौवर्णमयीं सुवृष्टिम् य एकभक्तोऽन्वहमेकवर्षं विशुद्धधीः 70 वारजापि समन्दभाग्योऽपि रमाकटाक्षात् भवेत् सहस्राक्षशताधिकश्रीः श्रीशाङ्घ्रिभक्तिं हरिदासदास्यं प्रसन्नमन्त्रार्थदृढैकनिष्ठाम् गुरो स्मृतिं निर्मलबोधबुद्धिं प्रदेहि मातः परमं पदं श्रीः पृथ्वीपतित्वं पुरुषोत्तमत्वं विभूतिवासं विविधार्थसिद्धिं सम्पूर्णकीर्तिं बहुवर्षभोगं प्रदेहि मे देवि पुनः पुनस्त्वम् वादार्थसिद्धिं बहुलोकवश्यं वयस्थिरत्वं ललनासु भोगं पौत्रादिलब्धिं सकलार्थसिद्धिं प्रदेहि मे भार्गवि जन्म जन्मनि सुवर्णवृष्टिं कुरु मे गृहे श्रीः सुधान्यवृद्धिं कुरु मे गृहे श्रीः कल्याणवृद्धिं कुरु मे गृहे श्रीः विभूतिवृद्धिं कुरु मे गृहे श्रीः ध्यायेल्लक्ष्मीं प्रहसितमुखीं कोटिबालार्कभासाम् विद्युद्वर्णाम्बरवरधरां भूषणाढ्यां सुशोभाम् बीजापूरं सरसिजयुगं बिभ्रतीं स्वर्णपात्रं भर्त्रायुक्तां मुहुरभयदां मह्यमप्यच्युतश्रीः गुह्यादिगुह्यगोप्त्री त्वं गृहाणास्मत्कृतं जपम् सिद्धिर्भवतु मे देवि त्वत्प्रसादान्मयि स्थिता इति श्री अथर्वणरहस्ये श्रीलक्ष्मीहृदयस्तोत्रं सम्पूर्णम्।